नानागोत्रेभ्यः महाजनेभ्यः स्वस्ति वाच पुण्याः वाचन मंत्र जप दक्षिण मनसोत्साह अपरमिदहिरण्यं तुभ्यमहं सम्प्रददे। ओम वास्तोष्पदे प्रतिजानेक्षस्मान् स्वावेशो अनमेवो भव यत्वे महे प्रतितन्नो जुषस्वचन्न येधित्विपदेशं चतुष्पदे वास्तोष्पदे शक्मया सगुं सदा ते सक्षीमहि रन्मया गातुमत्याः आवह क्षेममुदयोगे वरन्नो यूयं बाधस्वस्तिभिः सदा नः अमीवः वास्तोष्पदे विश्वारूपाण्या विशन्न सखा सुसेवयेधिनः शुभगुं शुभम्। कल्याण महोत्सवाङ्घ्यं रक्षासूत्राराधनं करिष्ये इति संकल्प्य ओम श्रीं श्रियै नमः श्रियं च आवाह्य ओम रं सहस्रार हुं फटो सुदर्शनमावाह्य ओम आवाहयामि रत्नसिंहासनं समर्पयामि एते गंध अक्षत पुष्प धूप दीप उत्तरीयादि आभरणाज्जलङ्काराः सर्वोपचारान् समर्पयामि। रक्षासूत्रस्त्रीमन्नारायणः सुप्रीतः सुप्रसन्नो वरदो भवतु। देवस्य दक्षिणकरे कङ्कणं बद्ध्वा ओम विश्वेत्तादे सवनेषु प्रवाच्याय च गर्धमगवनेन्द्र शृण्वते पारावदं यत्पुरुषमृतं वस्वभावृणो शरभाय ऋषिबन्धवे यादाद्रिवास गोविन्द लक्ष्मीनारसिंहस्वामी गोविन्द। ओम बृहत्सामक्षत्रभद्रुतवृष्णियं दृष्टभौजशिबिदमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षा। ओम बृहत्सामक्षत्रभद्रुतवृष्णियं दृष्टभौजशिबिदमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षा। లక్ష్మీ నృసింహుడి రక్షా కంకణాలు అందరికీ దర్శనమిస్తున్నాయి. ఒక్కసారి నమస్కారం చేసుకోండి. లక్ష్మీ నృసింహ గోవింద గోవింద. శ్రమయోగ్యతా సిద్ధ్యర్థం ఆదౌ శ్వశుర